श्री चंद्रकवचस्तोत्रम्। ओम अस्य श्री चंद्रकवचस्तोत्र मंत्रस्य गौतम ऋषिः अनुष्टुप् छन्दः। श्री चंद्रो देवता चंद्रप्रीत्यर्थं जपे विनियोगः। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं। वासुदेवस्य नयनं शंकरस्य च भूषणम्। एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं। शशि पातु शिरोदेशं भालं पातु कलानिधिः। चक्षुषी चन्द्रमाः पातु श्रुति पातु निशापतिः। प्राणं शपाकरः पातु मुखं कुमुदबान्धवः। पातु कंठे च मे सोमः स्कन्धे जैवात्रिकस्तथा। करो सुधाकरः पातु वक्षः पातु निशाकरः। हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः। मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः। उरु तारापतिः पातु मृगाङ्को जानुनी सदा। अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा। सर्वाण्यानानि चाङ्गानि पातु चन्दूखिलं वपुः। एतद्धि कवचं दिव्यं भुक्ति मुक्ति प्रदायकं। यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं। वासुदेवस्य नयनं शंकरस्य च भूषणम्। एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं। शशि पातु शिरोदेशं भालं पातु कलानिधिः। चक्षुषी चन्द्रमाः पातु श्रुति पातु निशापतिः। प्राणं शपाकरः पातु मुखं कुमुदबान्धवः। पातु कंठे च मे सोमः स्कन्धे जैवात्रिकस्तथा। करो सुधाकरः पातु वक्षः पातु निशाकरः। हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः। मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः। उरु तारापतिः पातु मृगाङ्को जानुनी सदा। अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा। सर्वाण्यानानि चाङ्गानि पातु चन्दूखिलं वपुः। एतद्धि कवचं दिव्यं भुक्ति मुक्ति प्रदायकं। यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं। वासुदेवस्य नयनं शंकरस्य च भूषणम्। एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं। शशि पातु शिरोदेशं भालं पातु कलानिधिः। चक्षुषी चन्द्रमाः पातु श्रुति पातु निशापतिः। प्राणं शपाकरः पातु मुखं कुमुदबान्धवः। पातु कंठे च मे सोमः स्कन्धे जैवात्रिकस्तथा। करो सुधाकरः पातु वक्षः पातु निशाकरः। हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः। मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः। उरु तारापतिः पातु मृगाङ्को जानुनी सदा। अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा। सर्वाण्यानानि चाङ्गानि पातु चन्दूखिलं वपुः। एतद्धि कवचं दिव्यं भुक्ति मुक्ति प्रदायकं। यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं। वासुदेवस्य नयनं शंकरस्य च भूषणम्। एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं।
शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कंठे च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्ति मुक्ति प्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कंठे च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्ति मुक्ति प्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कंठे च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्ति मुक्ति प्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कंठे च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः
कटिं पातु सुधाकरः उरुतारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्ति मुक्ति प्रदायकं यः पठे शृणुयाद्वापे सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कंठे च मे सोमः स्कन्धे जयवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्ति मुक्ति प्रदायकं यः पठे शृणुयाद्वापे सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कंठे च मे सोमः स्कन्धे जयवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्ति मुक्ति प्रदायकं यः पठे शृणुयाद्वापे सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कंठे च मे सोमः स्कन्धे जयवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्ति मुक्ति प्रदायकं यः पठे शृणुयाद्वापे सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं
शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कंठे च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्ति मुक्ति प्रदायकं यः पठे शृणुयाद्वापे सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कंठे च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्ति मुक्ति प्रदायकं यः पठे शृणुयाद्वापे सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कंठे च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्ति मुक्ति प्रदायकं यः पठे शृणुयाद्वापे सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कंठे च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः
हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्ति मुक्ति प्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कंठे च मे सोमः स्कन्धे जयवात्रिकस्तथा करु सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्ति मुक्ति प्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कंठे च मे सोमः स्कन्धे जयवात्रिकस्तथा करु सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्ति मुक्ति प्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्।